सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। दशकं 56। रुचिरकम्पितकुण्डलमण्डलः सुचिरमेषननर्दितपन्नगे अमरताडितदुन्दुभिसुन्दरं वियति गायति दैवतयौवते नमति यद्यदमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतं परिमतल्पदपङ्करुहाचिरं व्यहरताकरताळमनोहरं त्वदवभग्नविभुग्नफणागणे गलितशोणितशोणितपातसि फणिपतौ अवसीदति सन्नताः स्तदबलास्तव माधवपादयोः अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्यपतैस्तवैः नुनुपुरेश भवन्तमयन्त्रितं फणिवदो जनभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतिर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमते रमणकं व्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समं फणिवदो जनदत्तमणिव्रज ज्वलितहारदुकूलविभूषितः तटगते प्रमदाश्रुविमिश्रितैः समगता स्वजनैः दिवसावधो निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये तव कृशानुररुन्दसमन्ततः प्रबुदितानत पालय पालयेति उदयदार्तरवान् पशुपालकान् अवितुमाशुपपातमहानलं किमिह चित्रम् अयं खलु ते मुखं शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।